पूजयामि उदराय नमः उदरं पूजयामि उदयाय नमः उदरं पूजयामि विशालवक्षाय नमः वक्षस्थलं पूजयामि भीमाय नमः अधमं पूजयामि प्रधानधुरीणाय नमः हस्तं पूजयामि वनस्कन्धाय नमः शिवं पूजयामि समर्थाय नमः भद्रं पूजयामि गणासाय नमः नासिकं पूजयामि नवाधराय नमः अधरं पूजयामि श्रेष्ठकान्तभुवे नमः गोविन्दं पूजयामि कटाक्षवीक्षणाय नमः नेत्रं पूजयामि कर्णाय नमः सहस्रं पूजयामि सुधांशुवदनाय नमः वदनं पूजयामि नाय नमः नारायणं पूजयामि कुञ्चितमूर्तकाय नमः केशं पूजयामि कृत्यशिरस्काय नमः शिरं पूजयामि आत्मने नमः सर्वाणि पूजयामि మణి కనుకుంటే సర్వాంగ సుందరాంగుడే గురుదేవుడనుకుంటే అంగలింగము సంగమని ఇంగితం పెరుగంగనే సర్వాంగ పూజలు సంగమలని పూజా చేయగా పూజే हे गुरु महाराजा राजुला శ్రీమద్గురులకు అనంగ పూజ సమర్పయామి పత్ర పూజ చింత్యాయ నమః